सुप्रभात मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च समाचारं श्रोतुं साम्प्रतं समाचारं श्रूयन्ताम्। चन्द्रयान तृतीय गणाय प्रतिष्ठित प्रशस्तिः वाशिंगटन। चन्द्रस्य दक्षिण ध्रुवस्य उपरि यशस्वी रूपेण गगननौकायाः अवतरणं कृतवत्याः भारतीय बाह्याकाश संशोधन संस्थायाः चंद्रयान तृतीय गणाय अमेरिकायाः प्रतिष्ठितां जॉन एल जाक फिरगेट प्रशस्तिं दत्त्वा पुरस्कारः कृतः। बाह्याकाश क्षेत्रे संशोधनास्तरम् इतोपि वर्धयित्वा अन्येषां प्रेरणाप्रदात्री अभवत् इति इसरो संस्थायै प्रशस्तिः एषा प्रदत्ता। बाह्याकाशे भारतस्य नायकत्वं समग्रविश्वाय स्फूर्तिः इति इसरो संस्थाम् अश्लाघत। भारतीय दूतावास कार्यालय से ज्येष्ठ अधिकारी डीसी मंजुनाथ इसरो परतया प्रशस्तिं स्वीकरोत्। पत्र द्वारा मतदान मैसूरु लोकसभायाः सार्वत्रिक निर्वाचन संबंधे 85 वर्ष वयस्काः 40% अंगन्यूनाः विशेष चेतनाः पत्र द्वारा मतदानं कर्तुम् एप्रिल 13 दिनांकतः 18 दिनांकपर्यन्तं दिनानि निर्धारितानि। तदनुगुणं चामराजनगर क्षेत्रस्य व्याप्तो आहत्य 82,900 जनेभ्यः 85 वयस्केभ्यः 45,400 इति विशेषचेतनेभ्यः स्वगृहेषु मतदानं कर्तुं व्यवस्था कृता इति चामराजनगर मंडल निर्वाचनाधिकारिणी च शिल्पा नाग अवदत्। आह्वानं प्रदत्तं नवदेहली। एप्रिल 29 दिनांकात् आरभ्य जून मासस्य 4 दिनांकपर्यन्तम् अपि भारतदेशे निर्वाचन प्रक्रिया प्रचलिष्यति। एतस्याः प्रक्रियायाः प्रजाप्रभुत्वस्य पर्व इत्येव नाम दत्तम् अस्ति। इदं विश्वस्तरे एव बृहत् निर्वाचन पर्व वीक्षितुं भारतीय जनता पक्ष विभिन्न देशानां नैकराजकीय पक्षाणां नायकेभ्यः आह्वानं प्रायच्छत्। 100 कोटिजनाः अस्मिन् पर्वणि भागं वक्ष्यन्ति। अत्र निर्वाचन पर्व परिशीलयितुं प्रशासनारूढ पक्षस्य प्रचार परिपाठीं च साक्षात्कर्तुम् आगच्छन्तु इति आह्वानं पक्षेण दत्तम् अस्ति। विभिन्न देशानां 25 पक्षेभ्यः आह्वानं दत्तम् अस्ति। तेषु 13 पक्षाः स्वागमनं निश्चितम् इति अभणन्। एतेषां पक्षाणां प्रतिनिधयः निर्वाचनस्य तृतीये अथवा चतुर्थे स्तरे भारतम् आगत्य विविध राज्यानि यास्यन्ति। तदनु निर्वाचन स्वारस्यम् अनुभविष्यन्ति। अमेरिका देशे निर्वाचन पद्धतिः अन्यादृशी विद्यते, अतः तत्रत्य पक्षो नैव आहूतौ। चीना पाकिस्तान देशयोः पक्षाः अपि नाह्वान् भाजनाः सन्ति। यदि गण्याः आगमिष्यन्ति तदा तेभ्यः देहल्यां भारतीय निर्वाचन पद्धति विषये विवरणं दास्यते। तदनु पंचशानां वीक्षकाणां समूहाः संरच्यन्ते। तान् समूहान् निर्वाचन क्षेत्राणि प्रति नयन्ति। तदनु गण्याः मोदेः अमितशाहवर्यस्य च निर्वाचन समावेशान् अपि अक्षिसात् कुर्वन्ति। नाङ्गीकर्तुं शक्यते। कोलकाता पश्चिम बंगाल राज्यस्य मुख्यमन्त्रिणे ममता ब्यानर्जी राज्यस्य जनतां प्रति रमजान पर्वणः शुभाशयान् व्यतरत्। कोलकाता नगरे पर्वणः प्रार्थनायां भागम् ऊढ्वा सा अभाषत। तदा सा यदि वयम् एकतया भवामः तदा केनापि किमपि कर्तुं न शक्यते। पौरत्व परिष्करणस्य राष्ट्रिय पौरत्व पंजीकरणस्य
एक रूप नागरिक संहितायाश्च विधेयकानि कदापि अंगीकर्तुं न शक्यन्ते। निर्वाचन समये केचन उद्देश्यपूर्वकतया एव कोलाहलं जनयन्ति, परं भवन्तः तेषां षड्यन्त्रे न पतन्तु। इंडिया मैत्रीकूटेन सह संयोजन विषये पाश्चात् निर्णयः स्वीकरिष्यते। तृणमूल कांग्रेस पक्षस्य संग्रामः भारतीय जनता पक्षस्य विरोधे एव। अस्मिन् राज्ये कस्यापि मतम् अन्यं पक्षं यथा न गच्छेत् तथा जागरूकाः भवन्तु। भारतीय जनता पक्षः विपक्षाणां विरोधे प्रहाराय अन्वेषण संस्थानां दुरुपयोगं कुर्वन् अस्ति इति अवोचत्। सुवर्ण रामायणं श्रीरामाय अर्पितम्। अयोध्या। अत्र श्रीराम मंदिरे प्रतिष्ठापिताय बालरामाय भक्तेन एकेन सुवर्णपत्रेषु लिखितं रामायणम् अर्पितम्। भक्तस्य नामधेयं सुब्रह्मण्यन् लक्ष्मीनारायण इति विश्रान्तः IAS अधिकारी स्वजीविते रक्षितं समस्तं धनं रामायण दानाय व्ययितवान्। 7 किलोग्राम भारं सुवर्णं रामायण पुस्तक निर्माणाय उपयुक्तम् इति ज्ञायते। सुवर्ण रामायण ग्रन्थो देवालयस्य गर्भकुट्यां स्थापितमिति व्यवस्थापकैः कथितम्। अंत्यसंस्कारायोपि अवकाशो न लब्धः। नवदेहली। त्वरा परिस्थिति काले मातुः अंत्यक्रियां गन्तुमपि इंदिरानेत्रिकः कांग्रेस सर्वकार अवकाशं नादात् इति केन्द्र गृह सचिव राजनाथ सिंह आक्रोशं व्यक्तकरोत्। मोदी सर्वकार सर्वाधिकारं प्रदर्शयन् अस्ति इति कांग्रेस सर्वकारस्य नायकानां टीकायै सिंह वर्यः प्रतिक्रियां यच्छन्। त्वरा परिस्थितौ सर्वनायकान् कारागारं प्रैषयन्। तदा मम मातुः मस्तिष्क शस्त्रक्रिया प्रचलन्ती आसीत् चेदपि चिकित्सालयं गन्तुम् अवकाशं नादात्। कनिष्ठपक्षं मातुः अन्त्यक्रियायां भागं वोढुम् अवकाशं नादात् इति आक्रोशत्। त्यागपत्रम् अदात्। नवदेहली। आम आदमी पक्षस्य भ्रष्टाचारम् असहमानम्। आम आदमी पक्षस्य भ्रष्टाचारम् असहमानः तत्पक्षस्यैव सचिवः राजकुमारानन्दः स्वस्थानाय त्यागपत्रम् अदात्। मुख्यमंत्री अरविंद केजरीवालेन सह बहवः आम आदमी पक्षस्य नेतारः भ्रष्टाचार प्रकरणे भागिनः इति कृत्वा कारागारे प्रेषिताः सन्ति। अरविंद केजरीवालः स्वबन्धनम् असमीचीनम् इति पृष्ट्वा उच्च न्यायालयम् अगच्छत्। परम् उच्च न्यायालयः तस्य आवेदनपत्रम् अमान्यम् अकरोत्। एतस्य पृष्ठभूमौ राजकुमारानन्दः त्यागपत्रम् अदात्। तदनु स्वत्यागपत्रदान विषयं स्पष्टीकुर्वन् राजकुमारः आनन्दः एतावत् पर्यन्तमपि मम पक्षस्य नायकाः विना कारणं दुरुद्देश्यतया एव प्रकरणे स्थाप्यमानाः वर्तन्ते। नास्ति तेषां दोषः इति अजनान। परं यदा उच्च न्यायालयः एव आवेदनपत्रं तिरस्करोत् तदा भ्रष्टाचारः सत्यः इति ज्ञानम् उदितम्। अतएव कारागारं गतोपि अरविंद केजरीवालः त्यागपत्रं नादात्। एतादृशसमये पक्षे वर्तितुं न शक्नोमि। अतएव सचिव स्थानाय पक्षस्य प्राथमिक सदस्यत्वाय च त्यागपत्रं दत्तवान् इति अवोचत्। शरणागताः रांची। झारखंड राज्यस्य पश्चिम सिंहभूम मंडले 12 नक्सल समूहस्य उग्रकर्मिणः गुरुवासरे शरणागताः अमुं विषयम् आरक्षकाः स्पष्ट्यकुर्वन् ते नक्सल समूहे सारांडा कोल्हा नारायण प्रदेशयोः निर्वहन्तः आसन्। ते भद्रता दलीयानां पुरतः
आगत्य शरणागताः अभूवन् तेषाम् उग्रकर्म असहमानः सर्वकारः तेषां ग्राहकेभ्यः अथवा तेषाम् अभिज्ञानं दत्तवद्भ्यः कोटिरूप्यकाणां धनोपायनं घोषितवान् अवर्तत। पश्चिम सिंह भूमण्डलं तु नक्सल पीडितम् इति एव कुख्यातम् अस्ति। श्रोतारः अग्रे सरामः। भारते मार्गयात्रा माले भारतदेशेन सह सम्बन्धशैथिल्येन भारतदेशेन सह सम्बन्धशैथिल्येन माल्डीव्स् देशः सम्प्रति प्रवासी जनानां ह्रासम् अनुभवन् अस्ति। अतः स्वायस्य वर्धनं चिकीर्षुः माल्डीव्स् सदेशः माल्डीव्स् देशः भारतीय प्रवासी जनान् आकर्षितुं भारते मार्गयात्रां कर्तुं निरनयत्। एतदर्थं माल्डीव्स् देशस्थे भारतीय राजतान्त्रिक कार्यालये माल्डीव्स् देशस्य प्रवासोद्यम संघः सभाम् अकरोत्। भारते मार्गयात्रां कृत्वा सामाजिक जालपुट द्वारा च भारतीयान् आकर्षितुं यत्नः क्रियेत इति सभायां निर्णयः स्वीकारि। माल्डीव्स् देशस्य अध्यक्षः भारत विरोधी नीतिम् आप्तवान्, अत एव भारतीयानां प्रवासः न्यूनः अभवत्। प्रशांत किशोरेण कथितं कियदवतिथम्। डॉक्टर वी.डी. हेगड़े मैसूरु अस्त्येव कौतूहलं लोकसभा निर्वाचन फलितांशं ज्ञातुम्। अत्र विषये सम्प्रति भविष्यद्वादिनो बहूयमानाः सन्ति। तेषु अन्यतमः प्रशांत किशोर इति नावगन्तव्यम्। सोऽस्ति निर्वाचन विशेषज्ञः। यो निर्वाचन विशेषज्ञो भविष्यद्वादी भवति तस्य वचांसि श्रोतव्यानि एव। तन्मते एषमो भारतीय जनता पक्षः दक्षिण भारते पूर्व भारते च विक्रमं साधयति। तेलंगाना राज्ये मतार्जन दृष्ट्या भारतीय जनता पक्षः प्रथम स्थाने द्वितीय स्थाने वा वर्तिष्यते। उत्कल राज्ये स्थानार्जन दृष्ट्या स एव प्रथमो भविष्यति। पश्चिम बंगालेपि सैव स्थितिः तस्य इति अनुकूलः परिसरो व्याहरति। तमिलनाडु राज्ये भारतीय जनता पक्षस्य एषमः मतार्जन प्रमाणं वर्धते विस्मापनं च भवति। हिंदी भाषी राज्येषु भारतीय जनता पक्षः 39,200 स्थानानि प्राप्य विजयी भवति। एनडीए पक्ष समूह 400 स्थानानि लप्स्यते इति एतावदुक्तं प्रशांत किशोरेण। एतावान् विश्वासो भारतीय जनता पक्षस्य कुत आयातः इति पृष्टो मोदी वर्यम् अंगुल्या निर्दिश्य तत आयातः इति प्रोच्य उत्तरति। ये स्पृहणीयाः गुणाः नेतृत्वं सृजन्ति ते तु मोदीवर्ये मृग्यन्ते मृग्याश्च। प्रतिपक्ष नेतार एव राहुले न सन्ति संजात प्रत्ययाः। भारते ये प्रादेशिक पक्षाः सन्ति तेषां परिमितता तान् बाधते। अतः ते राष्ट्रीय स्तरे करिचिन्न वर्धिष्यन्ते। अतः प्रजाप्रभुत्वे मतदातार एव प्रभव। योगी मतानुसारेण मतदातुः एकैकं मतमपि अर्हाय दत्तं दीयमानं च सौराज्यं सृजति। खलहस्तगतं तन्मतं भारतास्तित्वं बाधते। भारत रक्षक विजयी भवेत् इति। भारत रक्षक विजयी भवेत् इति भवेत् इति बुभ्रूमः। प्रिय श्रोतारः अग्रे किञ्चित् पठामः। श्रीराम प्रतिष्ठाय इति वृत्तम्। अयोध्या क्षेत्रे प्रकल्पित राम मन्दिरस्य गर्भगृहे प्रतिष्ठापित राम विग्रहस्य उच्चैस्त्वं 150 अंगुलोऽस्ति। विग्रहस्य भारः 200 किलो भार परिमाणं वर्तते। धनुर्धारी 5 वर्षीय बाल रामस्य आकारः। कर्नाटक राज्यस्य मैसूरु नगरस्य शिल्पिना अरुण योगी राज वर्येण अयं विग्रह उत्टङ्कितः निर्मितः शोभते। विग्रहोऽयं कृष्णशीलया निर्मितः सहस्राधिक वर्षपर्यन्तमपि अन्यूनं सुदृढं सुस्थिरं शोभते। कृष्णशीला कर्नाटक राज्यस्य हेगडेवकोटे उपमण्डलस्य समुपलब्धा। अस्य विग्रहस्य मुखे
मुग्धता अस्य विग्रहस्य मुखे पंचवर्षीय बालकस्य मुग्धता सौम्यता मन्दहासः रावणीयकथा सौन्दर्यञ्च विद्यन्ते एवं बाह्याकाश विज्ञानिनां विचारानुसारेण अपि विग्रहस्य आयामः औन्नत्यञ्च कृतं येन कारणेन उत्तर भारत देवालयेषु क्वचिदपि गत 30 वर्षेषु एतादृश विन्यास न समुपकल्पित इति न्यासस्य प्रधान कार्यदर्शी चंपतरायः अभिप्रैति। श्री राम मंदिरस्य पार्श्वभागे सीताकूपः इति प्रसिद्धः पुरातनकालस्य कूपो विद्यते। नैऋत्य दिग्भागे पुरातनः शिवस्य आलयः पुनर्नवीकृतः शोभते। तत्रैव कुबेरकिलायां जटायुः प्रतिमा स्थापिता विराजते। श्रोतारः अग्रे पुनः सरामः। अयोध्यायां बालराम मन्दिरस्य निर्माणं प्रपञ्चस्य जनानां स्वप्नः आसीत्। स स्वप्नः इदानीं साकारीभूतः। तद्विषयात्मकः लेखः श्रीराम प्रतिष्ठाय इति वृत्तम् इति विदुषा एच.वी. शिप्पवर्येण लिखितः। अयोध्या क्षेत्र दर्शनं स्वगृहे एव कर्तुं सुधर्मवाचकेभ्यः अवकाशोऽत्र उपकल्पितः। प्रिय श्रोतारः, अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनव वार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। नमः संस्कृताय।